तृतीय स्कंदः अथ अष्टादशोऽध्यायः 18th chapter from श्लोका 13. मैत्रेय उवाच सोऽदीक्षितो भगवता प्रलब्धश्चरुषा भृशम् आजहारोल्बनं क्रोधम् क्रीड्यमानो हि राडिव सृजन्नमर्षितश्वासात् मन्युः प्रचलितेन्द्रियः आसाद्यतरसादैत्यः गदयाभ्यहनद्धरिन् भगवान् तु गदाविन्दम् विसृष्टं रिपुनो रसि अवञ्चयस्थिरश्चीनः योगारूढ इवान्तकम् पुनर्गदां स्वामाद भ्रामयन्तम् अभीक्ष्णशः अभ्यदावदरिक्रुद्धः संभ्रम्भादष्टदच्छदम् गदया रातिं दक्षिणस्य भुवि प्रभुः आजग्ने सतुतां सौम्य गदया कोदिदोहनत् Ajak
ततश्च गदया रातिम् एवं गदाभ्यां गुर्वीभ्यां हर्यक्षो हरिरेव च निगीषया सुसंरब्धौ अन्योन्यम् अभिजग्नतुः स्पृदोस्तिग्मगदाहदङ्गयोः शतास्रवघ्राणविवृद्धमन्वोः विचित्रमार्गाञ्चरतोर्जिगीषया यवादिलायामिव सुष्पिनोर्मृधः तस्य यज्ञावयवस्य माया गृहीतवाराहतनोर्महात्मनः मह्यां द्विशतोर्विमर्दनम् दिदिक्षुरागादृशिभिर्वृतस्वराट् शौण्डीरमपैत साध्वसम् इतः प्रतीकारमहार्य विक्रमम् विलक्ष्य दैत्यं भगवान् सहस्रनीः जगाद नारायणमादिसूकरम्
ಏಷತೆ ದೇವದೇವಾನಾಂ ಅಂಘ್ರಿಮೂಲಮುಪೇಯುಷಾಂ ವಿಪ್ರಾಣಾಂ ಸೌರಭೇಯೀನಾಂ दुष्कृते अस्मद्रारवसुरः अन्वेषन्न प्रतिरथः लोकानटति कंटकः मैनं मायाविनं नृत्यम् निरङ्कुशम् असत्तमम् आक्रीडालवध्येव यथा शीविषमुत्थितम् तयावदेशवर्धेत त्वां वेलां प्राप्य दारुणः त्वां देवमायाम् आस्थाय तावज्जह्यगम् अच्युत
प्रभो उपसर्पति सर्वात्मन् सुराणां जयमावह अधुनैषोऽभिजिन्नाम योगो मौहूर्तिको ह्यगाते शिवाय नस्त्वं सुहृदाम् आशुनिस्तरदुस्तरम् दृष्ट्या त्वा विहितं मृत्युम् अयम् आसादित स्वयम् विक्रम्येनं मृधे हत्वा लोकानाधेहि शर्मणि